ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Narayaneeyam Dashakam 7 Shloka 1. एवं देव एवं देव एवं देव चतुर्दश आत्मक चतुर्दश आत्मक चतुर्दश आत्मक चतुर्दशात्मक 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 जगत् रूपेण जगत् रूपेण जगत् रूपेण जातः पुनः जातः पुनः जातः पुनः। एवं देव चतुर्दशात्मक एवं देव चतुर्दशात्मक एवं देव चतुर्दशात्मक जगत् रूपेण जगत् रूपेण जगत् रूपेण जातः पुनः जातः पुनः जातः पुनः। एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः। एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः। एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः। तस्य ऊर्ध्वं तस्य ऊर्ध्वं तस्य ऊर्ध्वं तस्योर्ध्वं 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 खलु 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 सत्योर्ध्वं खलु तस्योर्ध्वं खलु तस्योर्ध्वं खलु सत्यलोकनिलये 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 तस्योर्ध्वं खलु सत्यलोकनिलये तस्योर्ध्वं खलु सत्यलोकनिलये तस्योर्ध्वं खलु सत्यलोकनिलये। जातः असि जातः असि जातः असि जातोऽसि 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 धाता स्वयं धाता स्वयं धाता स्वयं जातोऽसि धाता स्वयं जातोऽसि धाता स्वयं जातोऽसि धाता स्वयं। तस्योर्ध्वं खलु सत्यलोकनिलये तस्योर्ध्वं खलु सत्यलोकनिलये तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं जातोऽसि धाता स्वयं जातोऽसि धाता स्वयं। तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। सत्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः। तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः। तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः। तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति यं शंसन्ति यं शंसन्ति हिरण्यगर्भं हिरण्यगर्भं हिरण्यगर्भम् अखिल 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 यं शंसन्ति यं शंसन्ति यं शंसन्ति हिरण्यगर्भमखिल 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 त्रैलोक्य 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 जीवात्मकं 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 त्रैलोक्यजीवात्मकं त्रैलोक्यजीवात्मकं त्रैलोक्यजीवात्मकं। यं शंसन्ति हिरण्यगर्भमखिल यं शंसन्ति हिरण्यगर्भमखिल यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं त्रैलोक्यजीवात्मकं त्रैलोक्यजीवात्मकम्। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम्। यः अभूत् यः अभूत् यः अभूत् योऽभूत् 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 स्फीतरजः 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 विकार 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 स्फीतरजो विकार स्फीतरजो विकार स्फीतरजो विकार विकसन् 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 स्फीतरजो विकार विकसन् स्फीतरजो विकार विकसन् स्फीतरजो विकार विकसन् योऽभूत् स्फीतरजो विकार विकसन् योऽभूत् स्फीतरजो विकार विकसन् योऽभूत् स्फीतरजो विकार विकसन्। नाना सिसृक्षा रसः नाना सिसृक्षा रसः नाना सिसृक्षा रसः योऽभूत् स्फीतरजो विकार विलसन् योऽभूत् स्फीतरजो विकार विकसन् योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः नाना सिसृक्षा रसः नाना सिसृक्षा रसः योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः। एवं चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम्। एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम्। एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम्। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः। एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम्। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः। एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम्। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकार विकसन् नाना सिसृक्षा रसः। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासिसृक्षारसः। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासिसृक्षारसः। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासिसृक्षारसः। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासिसृक्षारसः।